स्वर्वासेभ्यर्गौतमकीर्तिरुैर्गीतासभासु त्रिदशैः सदेति आकर्ण्यदेवर्षि मुखात् कृतघ्ना द्विजा किल शेष्यचित्ताः तैर्मायया सन्नमृतिः कृता गौः सा प्रेषिता गौतमहोमशालाम् अगानुमुनैर्जुह्वत एव वह्नौ हुङ्कारमात्रेण पपातचोर्व्यां हता हता गौरिह गौतमेनेत् उच्चैर्द्विजाः प्रोच्य मुनिं निनिन्दुः कोपः प्रलयानलाभस्तान् रक्तनेत्रः प्रशपन्नुवाच व्रतेषु यज्ञेषु निवृत्तिशास्त्रेष्वपि द्विजावो विमुखत्वमस्तु निषिद्धकर्माचरणे रतास्त स्त्रियप्रजाः वोपि तथा भवन्तु सत्सङ्गमो मास्तु जगज्जनन्याः कथामृते वो नरतिखलु स्यात् पाषण्डकापालिकवृत्तिपापैः पीडा भवेत ओ नरकेषु नित्यम् उक्त्वैव मार्यो मुनिरेत्यगाय याख्यां कृपार्द्रां भवतीं न नाम त्वमात्रदुग्धं भुजगाय दत्तं दातुः सदानर्थतमेव विद्धि सदेदृशी कर्म गतिर्महर्षे शान्तिं भजस्वं तप एव रक्ष मा कुप्यतामेव मृषिर्निशं य महानुतापार्द्रमणा बभूव शप्ताद्विजा विस्मृतवेदमन्त्र लब्ध्वा विवेकं मिलिता मुनिं तं प्राप्ताः प्रसीदेति मुहुर्वदन्तो न अतिष्ठन् कृपार्द्रणेत्रो मुनिराहणस्यान् मृषाहवचो मे नरके वसेत जायेत विष्णुर्भुवि कृष्णनामा वन्देत तं शापविमोचनार्थम् स्वपापमुक्त्यर्थमनन्तशक्तिम् देवीं सदा ध्यायत भक्तिपूताः सर्वत्र भूयात् शुभमित्युदीर्य गायत्री दद्यौ भवति महर्षिः मुञ्चानि मा वाक्यशरमण्यचित्ते कृतज्ञता मास्तु ममान्तरङ्गे निन्दानि मासज्जनमेष भीतो भवानि पापाद् वरदे नमस्ते